कुबेरमङ्गलसर्वभाग्यसुदर्शनचक्रः पद्मगदायुधश्रीलक्ष्मीनारायणदेवाय नमः ॐ श्रीं ह्रीं क्लीं देवाय नमः ॐ श्रीं ह्रीं क्लीं ज्ञानकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं वीरकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं योगकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वसौभाग्य कुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वतेजस्कुबेरदेवाय नमः ॐ ह्रीं श्रीं क्लीं जनवस्यकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं कान्तशक्तिकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं जय विजय जयविजयकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं ऐं लक्ष्मीं श्रीलक्ष्मी श्रीलक्ष्मी कमलधारिण्यै सिंहवाहिन्यै नमः श्रीधनाकर्षण श्रीधनाकर्षणश्रीमहालक्ष्मीसहितश्रीकुबेरमूलमन्त्रः श्रीधनदसौभाग्यलक्ष्मीकुबेरवैश्रवणाय मम कार्यसिद्धिं कुरु स्वाहा श्रीमहालक्ष्मी गायत्रीः ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीकुबेरगायत्रीः ॐ यक्षेषाय च विद्महे वैश्रावणाय धीमहि तन्नो धनदः प्रचोदयात् श्रीलक्ष्मीकुबेरगायत्री ॐ ह्रीं श्रीं धनलक्ष्मी च विद्महे कुबेरयुक्ता च धीमहि तन्नो कुबेरौ प्रचोदयात् श्रीमहालक्ष्मी महामन्त्रः ॐ श्रीं ह्रीं ऐं क्लीं नमो विष्णुवल्लभायै महामायै जगज्जनन्यै वा तलायै सकलाभीष्टदानदीक्षितायै वाग्नस्थितपूरकायै सर्वस्तिमूलधनायै श्रीकुबेरसहिता कुबेर सहिता श्री कुबेर सहिता महाकुबेरमङ्गलसर्वभाग्यसुदर्शनचक्रः लक्ष्मीनारायणदेवाय नमः महा। ॐ श्रीं ह्रीं क्लीं धनकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं ज्ञानकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं वीरकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं कुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वसौभाग्य कुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वतेजस्कुबेरदेवाय नमः ॐ ह्रीं श्रीं क्लीं जनवत्स्यकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं कान्तशक्तिकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं जय विजय कुबेर देवाय नमः ॐ श्रीं ह्रीं क्लीं ऐं लक्ष्मीं श्रीलक्ष्मी श्रीलक्ष्मी कमलधारिण्यै सिंहवाहिन्यै नमः श्रीधनाकर्षण श्रीमहालक्ष्मीसहितश्रीकुबेरमूलमन्त्रः श्रीधनदसौभाग्यलक्ष्मीकुबेरवैश्रवणाय मम कार्यसिद्धिं कुरु स्वाहा श्रीमहालक्ष्मी गायत्री ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीकुबेरगायत्री ॐ यक्षेषाय च विद्महे वैश्रावणाय धीमहि तन्नो धनदः प्रचोदयात् श्रीलक्ष्मी कुबेरगायत्रीः ॐ ह्रीं श्रीं धनलक्ष्मी च विद्महे कुबेरयुक्ता च धीमहि तन्नो लक्ष्मी लक्ष्मीकुबेरौ प्रचोदयात् श्रीमहालक्ष्मी महामन्त्रः ॐ श्रीं ह्रीं ऐं क्लीं नमो विष्णुवल्लभायै हामायै जगज्जनन्यै वा तस्सविलायै सकलाभीष्टदानदीक्षितायै वाग्नस्थितपूरकायै सर्वस्थितिमूलधनायै श्रीकुबेरसहिता हिता श्रीकुबेर सहिता ॐ श्रीं ह्रीं क्लीं महाकुबेरमङ्गलसर्वभाग्यसुदर्शनचक्रः पद्मगदायुधश्रीलक्ष्मीनारायणदेवाय नमः महा। ॐ श्रीं ह्रीं क्लीं धनकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं ज्ञानकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं वीरकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं कुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वसौभाग्य कुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वतेजस्कुबेरदेवाय नमः ॐ ह्रीं श्रीं क्लीं जनवत्स्यकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं कान्तशक्तिकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं जय विजय जयविजयकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं ऐं लक्ष्मीं श्रीलक्ष्मी श्रीलक्ष्मी कमलधारिण्यै सिंहवाहिन्यै नमः श्रीधनाकर्षण श्रीधनाकर्षणश्रीमहालक्ष्मीसहितश्रीकुबेरमूलमन्त्रः श्रीधनदसौभाग्यलक्ष्मीकुबेरवैश्रवणाय मम कार्यसिद्धिं कुरु स्वाहा श्रीमहालक्ष्मी गायत्रीः ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीकुबेरगायत्रीः ॐ यक्षेषाय च विद्महे वैश्रावणाय धीमहि तन्नो धनदः प्रचोदयात् श्रीलक्ष्मीकुबेरगायत्री ॐ ह्रीं श्रीं धनलक्ष्मी च विद्महे कुबेरयुक्ता च धीमहि तन्नो लक्ष्मी कुबेरौ प्रचोदयात् श्रीमहालक्ष्मी महामन्त्रः ॐ श्रीं ह्रीं ऐं क्लीं नमो विष्णुवल्लभायै महामायै जगज्जनन्यै वा तस्सविलायै सकलाभीष्टदानदीक्षितायै वाग्नस्थितपूरकायै सर्वस्थितिमूलधनायै श्रीकुबेरसहिता सहितायै श्री कुबेर सहिता ॐ श्रीं श्री महाकुबेरमङ्गलसर्वभाग्यसुदर्शनचक्रः लक्ष्मीनारायणदेवाय नमः महा। ॐ श्रीं ह्रीं क्लीं धनकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं ज्ञानकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं वीरकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं योगकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वसौभाग्यकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं सर्वतेजस्कुबेरदेवाय नमः ॐ ह्रीं श्रीं क्लीं जनवस्यकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं कान्तशक्तिकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं जय विजय जयविजयकुबेरदेवाय नमः ॐ श्रीं ह्रीं क्लीं ऐं लक्ष्मीं श्रीलक्ष्मी श्रीलक्ष्मी कमलधारिण्यै सिंहवाहिन्यै नमः श्रीधनाकर्षण श्रीधनाकर्षणश्रीमहालक्ष्मीसहितश्रीकुबेरमूलमन्त्रः श्रीधनदसौभाग्यलक्ष्मीकुबेरवैश्रवणाय मम कार्यसिद्धिं कुरु स्वाहा श्रीमहालक्ष्मी गायत्रीः ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीकुबेरगायत्रीः ॐ यक्षेषाय च विद्महे वैश्रावणाय तन्नो तन्नोदनदः प्रचोदयात् श्रीलक्ष्मीकुबेरगायत्री ॐ ह्रीं श्रीं धनलक्ष्मी च विद्महे कुबेरयुक्ता च धीमहि तन्नो लक्ष्मी कुबेरौ प्रचोदयात् श्रीमहालक्ष्मी महामन्त्रः ॐ श्रीं ह्रीं ऐं क्लीं नमो विष्णुवल्लभायै महामायै जगज्जनन्यै वा तस्सविलायै सकलाभीष्टदानदीक्षितायै वाग्नस्थितपूरकायै सर्वस्थितिमूलधनायै श्रीकुबेरसहिता कुबेर सहिता श्री कुबेर सहिता